श्रीगणेशाय नमः। अथ श्री त्रिपुरभैरवी अष्टोत्तर शतनाम स्तोत्रम्। श्रीदेव्युवाच। कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतम्। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच। शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लम्बोदरी लम्बकर्णा प्रलम्बितपयोधरा प्रत्यङ्गिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपालखट्वाङ्गधरा खड्गखर्परधारिणी कुमारी कुङ्कुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नन्दिकेश्वरपालिनी घरघरा घरघरा रावा घोरा घोरस्वरूपिणी कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामन्दरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंशप्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभम्। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच। कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतम्। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच। शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपालखट्वाङ्गधरा खड्गखर्परधारिणी कुमारी कुङ्कुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नन्दिकेश्वरपालिनी घरघरा घरघरा रावा घोरा घोरस्वरूपिणी कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामन्दरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंशप्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच। कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सलभैरव्या नाम्नामष्टोत्तरं शतं न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच। शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी। त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातक संहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपाल खट्वांगधरा खड्ग खर्परधारिणी कुमारी कुमकुमप्रीता कुंकुमारुणरंजिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नंदिकेश्वर पालिनी घर घरा रावा घोरा घोर स्वरूपिणी कलिघ्नि कलिधर्मघ्नि कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसंघ निवारिणी महोन्मत्ता महामत्ता महाविद्या महिमयी महायज्ञा महावाणी महामंदरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहास निरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका धनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंश प्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुर भैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यास शुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा। दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपालखट्वाङ्गधरा खड्गखर्परधारिणी कुमारी कुङ्कुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नन्दिकेश्वरपालिनी घरघरा घरघरा रावा घोरा घोरस्वरूपिणी कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामन्दरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका धनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंशप्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी। महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपाल खटवांगधरा खड्ग खर्परधारिणी कुमारी कुमकुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नंदिकेश्वर पालिनी घर घरा रावा घोरा घोर स्वरूपिणी कलिघ्नि कलिधर्मघ्नि कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसंघ निवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामंदरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहास निरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंश प्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभम्। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुर भैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यास शुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपाल खटवांगधरा खड्ग खर्परधारिणी कुमारी कुमकुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या। नंदिकेश्वर पालिनी घर घरा रावा घोरा घोर स्वरूपिणी कलिघ्नि कलिधर्मघ्नि कलिकौतुकनाशिनी किशोरी केशव प्रीता क्लेश संघ निवारिणी महोन्मत्ता महामत्ता महाविद्या महिमयी महायज्ञा महावाणी महामंदरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहास निरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोड़ा चौ दीर्घिका धनुजांतकरी दुष्टा दुःखदारिद्र्यभंजिनी दुराचारा चौ दोषघ्नि दमपत्नी दयापरा मनोभवा मनुमयी मनुवंश प्रवर्धिनी श्यामा श्याम तनुशोभा सौम्या शंभुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुर भैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातक संहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपाल खटवांगधरा खड्ग खर्परधारिणी कुमारी कुमकुमप्रीता कुंकुमारुणरंजिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नंदिकेश्वर पालिनी घर घरा रावा घोरा घोर स्वरूपिणी कलिघ्नि कलिधर्मघ्नि कलिकौतुकनाशिनी किशोरी केशव प्रीता क्लेश संघ निवारिणी महोन्मत्ता महामत्ता महाविद्या महिमयी महायज्ञा महावाणी महामंदरधारिणी। मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंशप्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभम्। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातकसंहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपालखट्वाङ्गधरा खड्गखर्परधारिणी कुमारी कुङ्कुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नन्दिकेश्वरपालिनी घरघरा घरघरा रावा घोरा घोरस्वरूपिणी कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामन्दरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी। मनुवंशप्रवर्धिनी। श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि। अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये। पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभम्। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे। सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच। कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे। भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच। शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं। यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना। आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी। त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी। मोहघ्नी मालती माला महापातकनाशिनी। क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः। त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी। देवकी देवमाता च देवदुष्टविनाशिनी। दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी। लम्बोदरी लम्बकर्णा प्रलम्बितपयोधरा। प्रत्यङ्गिरा प्रतिपदा प्रणतक्लेशनाशिनी। प्रभावती गुणवती गणमाता गुहेश्वरी। क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी। महामारी महामोहा महाक्रोधा महानदी। महापातकसंहर्त्री महामोहप्रदायिनी। विकराला महाकाला कालरूपा कलावती। कपालखट्वाङ्गधरा खड्गखर्परधारिणी। कुमारी कुङ्कुमप्रीता कुङ्कुमारुणरञ्जिता। कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी। नवीना निरदा नित्या नन्दिकेश्वरपालिनी। घर्घरा घर्घरा रावा घोरा घोरस्वरूपिणी। कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी। किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी। महोन्मत्ता महामत्ता महाविद्या महीमयी। महायज्ञा महावाणी महामन्दरधारिणी। मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी। अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी। दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका। दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी। दुराचारा च दोषघ्नी दमपत्नी दयापरा। मनोभवा मनुमयी मनुवंशप्रवर्धिनी। श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि। अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये। पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे। सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच। कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे। भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं। न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच। शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं। भैरव्यासशुभदं सेव्यं सर्वसम्पत्प्रदायकं। यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना। आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी। त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी। मोहघ्नी मालती माला महापातकनाशिनी। क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः। त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी। देवकी देवमाता च देवदुष्टविनाशिनी। दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी। लंबोदरी लंबकर्णा प्रलंबितपयोधरा। प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी। प्रभावती गुणवती गणमाता गुहेश्वरी। क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी। महामारी महामोहा महाक्रोधा महानदी। महापातक संहर्त्री महामोहप्रदायिनी। विकराला महाकाला कालरूपा कलावती। कपाल खटवांगधरा खड्ग खर्परधारिणी। कुमारी कुमकुमप्रीता कुङ्कुमारुणरञ्जिता। कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी। नवीना निरदा नित्या नन्दिकेश्वरपालिनी। घरघरा घरघरा रावा घोरा घोर स्वरूपिणी। कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी। किशोरी केशवप्रीता क्लेशसङ्घनिवारिणी। महोन्मत्ता महामत्ता महाविद्या महीमयी। महायज्ञा महावाणी महामन्दरधारिणी। मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी। अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी। दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका। दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी। दुराचारा च दोषघ्नी दमपत्नी दयापरा। मनोभवा मनुमयी मनुवंशप्रवर्धिनी। श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि। अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये। पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत्। किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे। सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि। न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु। श्रीदेव्युवाच कैलासवासिन् भगवन् प्राणेश्वर कृपानिधे भक्तवत्सल भैरव्या नाम्नामष्टोत्तरं शतं न श्रुतं देवदेवेश वद मां दीनवत्सल। श्रीशिव उवाच शृणु प्रिये महागोप्यं नाम्नामष्टोत्तरं शतं भैरव्यास शुभदं सेव्यं सर्वसम्पत्प्रदायकं यस्यानुष्ठानमात्रेण किं न सिद्ध्यति भूतले। ॐ भैरवी भैरवाराध्या भूतिदा भूतभावना आर्या ब्राह्मी कामधेनुः सर्वसम्पत्प्रदायिनी त्रैलोक्यवन्दिता देवी महिषासुरमर्दिनी मोहघ्नी मालती माला महापातकनाशिनी क्रोधिनी क्रोधनिलया क्रोधरक्तेक्षणा कुहुः त्रिपुरा त्रिपुराधारा त्रिनेत्रा भीमभैरवी देवकी देवमाता च देवदुष्टविनाशिनी दामोदरप्रिया दीर्घा दुर्गा दुर्गतिनाशिनी लंबोदरी लंबकर्णा प्रलंबितपयोधरा प्रत्यंगिरा प्रतिपदा प्रणतक्लेशनाशिनी प्रभावती गुणवती गणमाता गुहेश्वरी क्षीराब्धितनया क्षेम्या जगत्त्राणविधायिनी महामारी महामोहा महाक्रोधा महानदी महापातक संहर्त्री महामोहप्रदायिनी विकराला महाकाला कालरूपा कलावती कपालखट्वाङ्गधरा खड्गखर्परधारिणी कुमारी कुमकुमप्रीता कुङ्कुमारुणरञ्जिता कौमोदकी कुमुदिनी कीर्त्या कीर्तिप्रदायिनी नवीना निरदा नित्या नंदिकेश्वरपालिनी घरघरा घरघरा रावा घोरा घोर स्वरूपिणी कलिघ्नी कलिधर्मघ्नी कलिकौतुकनाशिनी किशोरी केशवप्रीता क्लेशसंघनिवारिणी महोन्मत्ता महामत्ता महाविद्या महीमयी महायज्ञा महावाणी महामन्दरधारिणी मोक्षदा मोहदा मोहा भुक्तिमुक्तिप्रदायिनी अट्टाट्टहासनिरता क्वणन्नूपुरधारिणी दीर्घदंष्ट्रा दीर्घमुखी दीर्घघोणा च दीर्घिका दनुजान्तकरी दुष्टा दुःखदारिद्र्यभञ्जिनी दुराचारा च दोषघ्नी दमपत्नी दयापरा मनोभवा मनुमयी मनुवंशप्रवर्धिनी श्यामा श्यामतनुशोभा सौम्या शम्भुविलासिनी इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं भैरव्या देवदेवस्यास्तव प्रीत्यै सुरेश्वरि अप्रकाश्यमिदं गोप्यं पठनीयं प्रयत्नतः। देवीं ध्यात्वा सुरां पीत्वा मकारैः पञ्चकैः प्रिये पूजयेत् सततं भक्त्या पठेत् स्तोत्रमिदं शुभं। षण्मासाभ्यन्तरे सोऽपि गणनाथ समो भवेत् किमत्र बहुनोक्तेन त्वदग्रे प्राणवल्लभे। सर्वं जानसि सर्वज्ञे पुनर्मां परिपृच्छसि न देयं परशिष्येभ्यो निन्दकेभ्यो विशेषतः। श्री त्रिपुरभैरवी देव्यार्पणमस्तु।